सर्वशेषम्। ॐ भद्रं कर्णीभिश्रुणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैः सुष्ठुवाङ्मनस्तनोभिः, द्यशेम देवहिदं न्यदायो, स्वस्ति न इन्द्रो वृत्रश्रवाः, स्वस्ति न पूषा विश्ववेदाः, स्वस्ति नस्ताक्षो अनिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। ॐ नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं हर्तासि, त्वमेव केवलं दर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं कल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं, हृदं वच्मि सत्यं वच्मि अवक्तं माम् अववक्तारम् अवशोर्तारम् अवधादारम् अवानोचारम् अवशिष्यम् अवपुरस्ताद् अवदक्षिणाताद् अवपश्चाताद् अवोत्तराताद् अवचोत्वाताद् अवधराताद् सर्वतो मां पाहि पाहि समन्ताद्। त्वं वाङ्मयस्तं चिन्मयः, त्वमानन्दमयस्तं ब्रह्ममयः, त्वं सच्चिदानन्दधियोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि, सर्वं जगदिदं तत्तो जायते, सर्वं जगदिदं दत्तो शिष्टदि, सर्वं जगदिदं तैलयमीषदि, सर्वं जगदिदं त्वयि प्रत्येदि, त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयाधीतः, त्वं अवस्त्रयाधीतः, त्वं देहत्रयाधीतः, त्वं कालत्रयाधीतः, त्वं मूलाधारस्ति दोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वं योगिनो ध्यायन्ति नित्यं, त्वं ब्रह्मास्तं विष्णोस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवःस्वरूपं गणादीं पूर्वमुच्चार्य वर्णादींस्तदनन्दनम् अनुस्वारपरतरः अग्रेन्दुलसिदं तानि तारेण रुद्धम् एतत्त्वमनुस्वरूपं गगारपूर्वरूपम् अगारो मध्यमरूपम् अनुस्वार शान्त्यरूपं बिन्दुरुत्तररूपं नादत्सन्धानं सगं हिदासन्धिः सैषा गणेशरीत्या गणगर्षिः निर्चित्गायत्री छन्दः गणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्दाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्दं चतुर्हस्तं पाशमं कुशधारिणं रथं च वरदं हस्तेभिप्राणं मूषकत्वजं रक्तं लम्बोदरं शोर्पकर्णकं रक्तवाससं